नमः सहमानाय निव्याधिन अव्याधिनीनां पतये नमो नमः ककुबाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो नीचैरवे परिचरायारण्यानां पतये नमो नमः स्कृकाविभ्यो जिगागं सद्भ्यो मुष्णतां पतये नमो नमो सीमद्भ्यो नक्तञ्चरभ्यः प्रकृन्तानां पतये नमो नमो उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः ईशुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विश्रुतभ्यश्च वो नमो नमो शद्भ्यो विद्यभ्यश्च वो नमो नमो आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जागृद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः। ॐ शञ्च मे मयच्च मे प्रियञ्च मे अनुकामच्च मे कामच्च मे सौमनसच्च मे भद्रञ्च मे श्रेयश्च मे वशश्च मे यशश्च मे भगञ्च मे द्रविणञ्च मे यन्ता च मे दत्ता च मे क्षेमच्च मे धृतिश्च मे विश्वञ्च मे महच्च मे समिच्च मे ज्ञात्रञ्च मे सूच्च मे प्रसूच्च मे सिरञ्च मे लयच्च मा ऋतञ्च मे अमृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुच्च मे दीर्घायुत्वञ्च मे अनमित्रञ्च मे अभयञ्च मे सुगञ्च मे शयनञ्च मे सुसा च मे सुदिनञ्च मे इति तृतीयोऽनुवाकः।